श्रीभूस्तुतिः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्ताम् सदा हृदि। सङ्कल्पकल्पलतिकाम् अवधिम् क्षमायाः स्वेच्छावराहमहिषीम् सुलभानुकम्पाम् विश्वस्य मातरमकिञ्चन कामधेनुम् विश्वम्भराम शरणः शरणम् प्रपद्ये। सङ्कल्पकल्पलतिकाम् अवधिम् क्षमायाः स्वेच्छावराहमहिषीम् सुलभानुकम्पाम् विश्वस्य मातरमकिञ्चन कामधेनुम् विश्वम्भराम शरणः शरणम् प्रपद्ये। त्वाम् व्याहृतिः प्रथमतः प्रणवः प्रियम् ते संवेदयत्यखिलमन्त्रगणस्तमेव इत्थम् प्रतीतविभवामितरेष्विदानीम् स्तोतुम् यथावदवनेक इवार्हति त्वाम्। नित्यम् हिताहितविपर्ययबद्धभावे त्वद्वीक्षणैकविनिवर्त्य बहुव्यपाये मुग्धाक्षरैरखिलधारिणि मोदमाना मातस्तनन्धय धियम् मयि वर्तयेथाः। सङ्कल्पकिङ्करचराचरचक्रवाळम् सर्वातिशायिनमनन्तशयस्य पुंसः भूमानमात्मविभवैः पुनरुक्तयन्ती वाचामभूमिरपि भूमिरसि त्वमेका। वेधस्तृणावधिविहारपरिच्छदम् ते विश्वम् चराचरतया व्यतिभिद्यमानम् अम्ब त्वदाश्रिततया परिपोषयन्ती विश्वम्भरस्य दयितासि तदेकनामा। सर्वम् सहेत्यवनिरित्य चलेति मातः विश्वम्भरेति विपुलेति वसुन्धरेति अन्यानि चान्यविमुखान्यभिधानवृत्त्या नामान्यमूनि कथयन्ति तवानुभावम्। तापान् क्षिपन् प्रसविता सुमनोगणानाम् प्रच्छाय शीतलतलः प्रदिशन् फलानि त्वत्सङ्गमात् भवति माधविलब्धपोषः शाखाशतैरधिगतो हरिचन्दनोऽसौ स्मेरेण वर्धितरसस्य मुखेन्दुना ते निस्पन्दताम् विजहतो निजया प्रकृत्या विश्रान्तिभूमिरसि तत्त्वतरङ्गपङ्क्तेः वेलेव विष्णुजलधेरपृथग्भवन्ति स्वाभाविके वसुमतिश्रुतिभिर्विभाव्ये पत्युर्महिम्नि भवतीम् प्रतिपन्नवासाम् शङ्के विमानवहनप्रतिमासमानाः स्तम्बे रमप्रभृतयोऽपि वहन्ति सत्त्वाः सम्भावयन् मधुरिपुः प्रणयानुरोधात् वक्षस्थलेन वरुणालयराजकन्याम् विश्वम्भरे बहुमुखप्रतिपन्नभोगः शेषात्मना तु भवतीम् शिरसा दधाति। क्रीडावराहदयिते कृतिनक्षितीन्द्राः सङ्क्रन्दनस्तदितरेऽपि दिशामधीशाः
आमोदयन्ति भुवनान्यळिकाश्रितानाम् अम्बत्वदङ्घ्रिरजसाम् परिणामभेदैः भूतेषु यत्त्वदभिमानविशेषपात्रम् पोषम् तदेव भजतीति विभावयन्तः भूतम् प्रभूतगुणपञ्चकमाद्यमेतत् प्रायो निदर्शनतया प्रतिपादयन्ति कान्तस्तवैषकरुणा जलधिः प्रजानाम् आज्ञातिलङ्घनवशादुपजातरोषः अह्नाय विश्वजननि क्षमया भवत्या सर्वावगाहनसहामुपयात्यवस्थाम् आश्वासनाय जगताम् पुरुषे परस्मिन् आपन्नरक्षणदशामभिनेतु कामे अन्तर्हितेतरगुणादबलास्वभावात् औदन्वते पयसि मज्जनमभ्यनैषीः पूर्वम् वराहवपुषा पुरुषोत्तमेन प्रीतेन भोगि सदने समुदीक्षितायाः पादाहताः प्रलयवारिधयस्तवासन् उद्वाह मङ्गलविधेरुचिता मृदङ्गाः व्योमातिलङ्घिनि विभोः प्रलयाम्बुराशौ वेशन्तलेश इव मातुमशक्यमूर्तेः सद्यः समुद्रवसने सरसैरकार्षीः आनन्दसागरमपारमपाङ्गपातैः दंष्ट्राविदारितमहासुरशोणिताङ्कैः अङ्गैः प्रियस्तव दधे परिरम्भलीलाम् सा ते पयोधिजलकेळिसमुत्थितायाः सैरन्ध्रिकेव विदधे नवमङ्गरागम् अन्योन्यसम्बलनजृम्भिततूर्यघोषैः संवर्तसिन्धुसलिलैर्विहिताभिषेका एकातपत्रयसि विश्वमिदम् गुणैः स्वैः अध्यास्य भर्तुरधिकोन्नतमंसपीठम् भर्तुस्तमालरुचिरे भुजमध्यभागे पर्यायमौक्तिकवती पृषतैः पयोधेः तापानुबन्धशमनी जगताम् त्रयाणाम् तारापथे स्फुरसि तारकितानिषेव आसक्तवासवशरासनपल्लवैस्त्वाम् संवृद्धये शुभतटिद्गुणजालरम्यैः देवेश दिव्यमहिषीम् धृतसिन्धुतोयैः जीमूतरत्नकलशैरभिषिञ्चति द्यौः आविर्मदैरमरदन्तिभिरुह्यमानाम् रत्नाकरेण रुचिराम् रशनागुणेन मातस्त्रिलोकजननीम् वनमालिनीम् त्वाम् मायावराहमहिषीमवयन्ति सन्तः निष्कण्टकप्रशमयोगनिषेवणीयाम् छायाविशेषपरिभूतसमस्ततापाम् स्वर्गापवर्गसरणिम् भवतीमुशन्ति स्वच्छन्दसूकरवधूमवधूतपङ्काम् गण्डोज्ज्वलाम् गहनकुन्तलदर्शनीयाम् शैलस्तनीम् तरलनिर्झरलम्बहाराम् श्यामाम् स्वतस्त्रियुगसूकरगेहिनी त्वम् व्यक्तिम् समुद्रवसनामुभयीम् बिभर्षि निःसंशयैर्निगमसीमनिविष्णुपत्नी प्रख्यापितम् भृगुमुखैर्मुनिभिः प्रतीतैः
पश्यन्त्यनन्न परधीरसंस्कृतेन सन्तः समाधिनयनेन तवानुभावम् सञ्चोदिता करुणया चतुरः पुमर्थान् व्यातन्वती विविधमन्त्रगणोपगीता सञ्चिन्त्यसे वसुमतिस्थिरभक्तिबन्धैः अन्तर्बहिश्च बहुधा प्रणिधानदक्षैः क्रीडागृहीतकमलादिविशेषचिह्नाम् विश्राणिताभयकराम् वसुधे सभूतिम् दौर्गत्यदुर्विषविनाशसुधानदीम् त्वाम् सञ्चिन्तयन् हि लभते धनदाधिकारम् उद्वेलकल्मषपरम्परितादमर्षात् उत्तंसितेन हरिमञ्जलिनाप्यधृष्यम् आकस्मिकोऽयमधिगम्य यतिप्रजानाम् अम्ब त्वदीयकरुणा परिणाम एव प्रत्येकमब्दनियुतैरपि दुर्व्यपोहात् प्राप्ते विपाकसमये जनितानुतापात् नित्यापराधनिवहाच्चकितस्य जन्तोः गन्तुम् मुकुन्दचरणौ शरणम् क्षमे त्वम् त्राणाभिसन्धिसुभगेऽपि सदा मुकुन्दे संसारतन्त्रवहनेन विलम्बमाने रक्षाविधौ तनुभृतामनघानुकम्पा मातः स्वयम् वितनुषे महतीमपेक्षाम् धर्मद्रुहम् सकलदुष्कृतिसार्वभौमम् आत्मानभिज्ञमनुतापलवोज्झितम् माम् वैतानसूकरपतेश्चरणारविन्दे सर्वम् सहे ननु समर्पयितुम् क्षमा त्वम् तापत्रयीम् निरवधिम् भवती दयार्द्राः संसारघर्मजनिताम् सपदि क्षिपन्तः मातर्भजन्तु मधुरामृतवर्षमैत्रीम् मायावराहदयिते मयिते कटाक्षाः पत्युर्दक्षिणपाणिपङ्कजपुटे विन्यस्तपादाम्बुजा वामम् पन्नगसार्वभौमसदृशम् पर्यङ्कयन्ती भुजम् पोत्रस्पर्शलसत्कपोलफलका फुल्लारविन्दे क्षणा सा मे पुष्यतु मङ्गलान्यनुदिनम् सर्वाणि सर्वम् सः पत्युर्दक्षिणपाणिपङ्कजपुटे विन्यस्तपादाम्बुजा वामम् पन्नगसार्वभौमसदृशम् पर्यङ्कयन्ती भुजम् पोत्रस्पर्शलसत्कपोलफलका फुल्लारविन्दे क्षणा सा मे पुष्यतु मङ्गलान्यनुदिनम् सर्वाणि सर्वम् सः अस्येषाना जगत इति या श्रूयते विष्णुपत्नी तस्या स्तोत्रम् विरचितमिदम् वेङ्कटेशेन भक्त्या श्रद्धाभक्तिप्रचय गुरुणा चेतसा संस्तुवानः यद्यत्काम्यम् सपदि लभते तत्र तत्र प्रतिष्ठाम् अस्येषाना जगत इति या श्रूयते विष्णुपत्नी तस्या स्तोत्रम् विरचितमिदम् वेङ्कटेशेन भक्त्या श्रद्धाभक्तिप्रचय गुरुणा चेतसा संस्तुवानः यद्यत्काम्यम् सपदि लभते तत्र तत्र प्रतिष्ठाम् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।